यदा गन्धर्वसंग दशरथाय नमः। यदा गन्धर्वसंग कौशलमाताय नमः। यदा गन्धर्वसंग भगवान पुरुषोत्तम श्री रामचंद्राय श्री चरणाय नमः। বাজানা রে বাজানা। গায়ে জল নেই, জোরে বাজা। জোরে হবে না। ঘন্টাটা তো ছোট, দুটো হবে। এই জলের বোতলে লাথি মারিস না স্যার, বাতাসা জল আছে। কালকে আমরা তো সবাই নাচছিলাম, আমাদের ফোনে সব দেখা। वसरणं विशरदां विश्वबीजं निखिलवयाहरं पञ्चवाक्त्रां त्रिनित्यम् ॐ हं शिवाय श्रीचरणाय नमः। एताद्गन्धयमं हं शिवाय नमः। एतदवस्वां ॐ हं शिवाय नमः। प्रज्वलधूपयं ॐ हं शिवाय नमः। प्रज्वलदीपयं हं शिवाय नमः। एत्राननैवेद्यम् ॐ हं शिवाय निवेदयामि वस्त्रः। ॐ नमः शिवाय सन्त्राय करणात्राय हेतवे निवेदयामि संगते शलाय नमः। यदा गन्धर्वस्वं शिववाहन वृषभाय नमः। शिवायं हर हर बम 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 देवादिदेव शंकर भोलानाथ महामृत्युंजय रुद्राय नीलकंठाय शिवाय नमः। ॐ जटाटवी गलज्ज्वला प्रवाहुकाविद्रस्रले गलेवलम्बृलम्बृतम्बुजङ्गतङ्गमालिकम् दभट्यमट्यमण्डिनादभट्टभर्वयं चकार चण्डतण्डवं दनातना शिवा शिवं जटाकटाः सम्भ्रमण्यनिर्जरे विलालवेच वल्लरे विराजमानमर्दने नगद्य गज्जुगज्ज्वलाललट्टभट्टभावके किशारचन्दशेखरे रते प्रतिक्षणं मम धराधरिणि नन्दिनी विलासबन्ध बन्धुरस्फुरिगन्ध सन्तति प्रमादमान मानसे। প্রদীপ জ্বালাবো। হয়ে গেলেই ভিডিও করা। মাঝখানে টিপবে না, মাঝখানে টিপবে না, বন্ধ করলে এটা বন্ধ করবে, তাহলে ফের ব্যাক হয়ে যাবে। সর্বার্থ শরণে ত্রম্বকে গৌরী নারায়ণী নমস্তুতে। অং দত্ত যজ্ঞ বিনাশিন্নায় মহাগৌরায় অগ্নি ঘটে পরিবৃত হই ভদ্রকাল্যাণী নমো নমঃ। শরণাগত দীনার্থ পরিত্রাণ পরায়ণে।